अस्मिन् देशे धर्मपथे सञ्चरतां सर्वेषां सज्जनानां सदाचारविषये महान् आदरः भवति। ते तावत् सर्वदा चिन्तयन्ति अस्मिन् देशे सर्वे मनुष्याः सदाचारसम्पन्नाः भूयासुः इति। यदि सर्वेषां मनुष्याणां सदाचारसम्पन्नता भवति तदा अस्मिन् देशे संस्कृतिः सुस्थिरा भवति, एवं सर्वेषां जीवनानि सुखमयानि संवर्धन्ते। किन्तु बहवः जनाः सदाचारात् बहिः अनाचारम् अथवा दुराचारं वा आश्रयन्ते। अनाचारेण का हानिः इत्युक्ते, यः अनाचारं करोति तदा स्वस्यैव तेन अनाचारेण हानिः भवति। किन्तु यः दुराचारं करोति तदा तेन दुराचारेण स्वस्यैव न अन्येषां स्वसमीपस्थानाम् एवं समाजस्यापि हानिः भवत्येव। तत् कथमिति चेत्, कश्चन मद्यपानं करोति तर्हि तेन मद्यपानेन स्वस्यैव प्राणहानिः अथवा आरोग्यभङ्गः भवति। किन्तु यः स्त्रीषु सज्जनेषु वा वञ्चनबुद्ध्या प्रवर्तते तदा स्वस्यैव हानिर्न अन्येषामपि हानिः भवति। अतः सदाचारम् आश्रयन्तां वा मा आश्रयन्तां वा अस्मिन् काले जनाः तथापि दुराचारापेक्षया अनाचारे एव प्रवर्तन्ताम्। दुराचारेण सर्वे हानिं गच्छन्ति, किन्तु अनाचारेण सर्वेषां हानिर्नास्ति। यः अनाचारकर्ता स्वस्यैव हानिः खलु। अतः ये तावत् दोषं कर्तुम् इच्छन्ति ते गुप्ततया दोषं कुर्वन्तु। यः कोऽपि दोषः भवतु, अन्येषां यथा क्लेशः न भवति, तेन दोषेण अन्येषां सम्बन्धः यथा न भवति तथा तादृशदोषं कुर्वन्तु। तेन समाजः रक्षितः भवति, सज्जनाः रक्षिताः भवन्ति, स्त्रियः रक्षिताः भवन्ति। अतः दुराचारापेक्षया अनाचार एव वरं खलु। सदाचारे प्रवर्तन्ताम् इति वचनं केषां वक्तुं शक्नुमः, कति जनानां वक्तुं शक्नुमः। अत एव दुराचारापेक्षया अनाचार एव वरम्। अनेन सज्जनाः रक्षिताः भवन्ति खलु।